శ్రీమన్నారాయణీయం 20వ దశకం కళ్యాణరూపాయరాగం. ప్రియవ్రతస్య ప్రియపుత్రబోధాదాగ్నిత్రరాజాత్వుదితోగినాభిः త్వాం దృష్టవానిష్టదమిష్టిमध्ये తవైవ దుష్ట్యై కృతయజ్ఞకర్మా అభిష్టుదస్తత్ర మునీశ్వరైస్త్వం राज्ञस्वतुल्यं सुतमर्द्यमानः स्वयं जनिष्येगमिति ब्रुवाणः तिरोददा बर्हिषि विश्वमूर्ते नाभिप्रियाया मतमैरुदेव्यां द्वमंशतो भूर्षभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविदाशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निदायनाभिः सगमेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गदः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन त्व्यददासु वर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अदोद्वहन्नात्मरदाशयोऽपि अजीजनस्तत्र शतं धनुजान् येषां शिदीशो भरदोग्रजन्मा नवा भवन् योगी वरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकाद्वशीदिस्तव शेषपुत्रास्तपोबलाद् भूसुर भीयमीयुः उक्त्वा सुदेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्विदमुक्तिमार्गं स्वयं गदः पारमहंस्य वृद्धिं मदा जडोन्मत्तपिशाचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्व निरस्यमानः विकारहीनोऽपि चचार कृष्णां महीमहीनात्मरसाभिलीनः शयोवृतं गो मृगकागचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाकृदाङ्गकुडकाचले त्वं तापान्ममापा गुरुवादनाथ. श्रीहरे नमः.